जातवेद से सुनब मसो मम राते यतो निदहाति वेदः सनः पर्षददि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टा दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथ्वी बहुलान उर्वे भवातोकायतनयाय संयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननावधुरितादिपर्षे अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तनूना मृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सदस्तात् सनः पर्षददि दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमेढ्यो अध्वरेषु सनाच्च होतानव्यश्च सत्से स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरणुसञ्चरेम नाकस्य पृष्टमभिसंवसा नो वैष्णवीं लोक इह मादयन्ता कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः